श्रीसयतां यसा स्वाहा कर्तमेन प्रजा भूता मयि सम्भव कर्ममा श्रियं वासय मे कुले मातरं पद्ममालिनीं स्वाहा आपासृजन्तु सिद्धानि शिखिलेन्द्रपसुते गृहे निजदेवी मातरं श्रियं वासय मे कुले स्वाहा आद्रां पुष्करणीं पुष्टिं निगलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं गातवेदो महावः स्वाहा आद्रां व्याकरणीं लक्ष्मीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः स्वाहा तां मया महजातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दासो स्वं विन्देयं पुरुषाणां स्वाहा यदुलीनतो भूत्वा दुर्यासां जगन्मः सूक्तां पञ्चदशकन्या श्रीकामः सततं जपे स्वाहा महालक्ष्मै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा अष्टपूर्वां रथमध्यां हस्तिनाथं प्रमोदनीं श्रियं देवीमुपक्रे श्रीमां देवी जुषतां स्वाहा षोडशीलां हिरण्यप्राकारां मात्रां जलन्तीं रतां दर्पयन्तीं पद्मेश्यां पद्मवर्णां तामिहोमक्रे श्रियं स्वाहा चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजिष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये लक्ष्मीरेण सतां त्वं गृणे स्वाहा आदित्यवर्णे तपसो विजातो वनस्पतिर्नो विश्वोदबिल्वः तस्य फलानि तपसार्गन्तो आयान्तरायास्य वायाः लक्ष्मी स्वाहा उपयमां देवसखा देवस्य मणिनाथः प्रादुर्भूतोऽग्रासेन केलिमनिधिं ददातु मे स्वाहा सत्यपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वाणि विमुखैरः स्वाहा गन्धद्वारां दुराधर्षां सुवर्णरसस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः स्वाहा वह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषाणां स्वाहा अश्वपूर्वां रथमध्यां हस्तिनाथं प्रमोदनीं श्रियं देवीमुपक्रे श्रीमां देवीं जुषतां स्वाहा शोषितां हिरण्यप्राकारां मातां ज्वलन्तीं प्रभृतां दर्पयन्तीं पद्मेष्टितां पद्मवर्णां तामिहोपक्रे श्रियं स्वाहा चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये लक्ष्मीं सतां त्वं गृणे स्वाहा आदित्यवर्णे तपसो विजातो वनस्पतिर्नो विश्वोदबिल्वः तस्य फलानि तपसार्गन्तो आयान्तरायाश्च वायाः लक्ष्मी स्वाहा उपयेतु मां देवसखा केकैश्च मणिनाथः प्रादुर्भूतोऽस्मिन् वेदमिद्धिं ददातु मे स्वाहा श्रुतिवासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वाणि विमुखैरः स्वाहा गन्धद्वारां दुराधर्षां नित्यपुष्टां गणेशणीं ईश्वरीं सर्वभूतानां